हरिः ओम्। नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 25तमं दिनम्। अस्तु, एकवारं गतकक्षायाः पाठम् एकवारं स्मृत्वा अग्रे गच्छामः। गतकक्षायां वयं सूत्रद्वयं दृष्टवन्तः। शर्परे विसर्जनीयः वाशरी। तत्र शर्परे विसर्जनीयः वाशरी उभयत्रापि पुनः विसर्गस्य विसर्गादेशः एव भवति इति ज्ञातम्। अत्र शर्परे विसर्जनीयः इत्यत्र खर् वर्णे परे पुनः कीदृशः खर् वर्णः? शर्परः खर् वर्णः। तादृशः खर् वर्णः तादृशे खर् वर्णे परे विसर्गस्य पुनः विसर्गादेशः भवति। अत्र सरुः इत्यत्र तकारः खर् वर्णः, ततः परं सकारः अस्ति शर्वर्णः, अतः विसर्गस्य पुनः विसर्गविधानं भवति। अतः कहत्सरुः इति रूपं भवति। पुनः नृपक्षत्रियः इत्यपि रूपं भवति दृष्टम्। पुनः वाशरी इत्यत्र विकल्पेन शर्परे विकल्पेन विसर्गादेशः भवति। यदि विकल्प अभावे तत्र यथा स्थानम् अथवा यथा सन्धि तत्र सकारादेशः विसर्जनीयस्य सः इत्यनेन सकारादेशः भवति इति दृष्टम्। अतः वृक्षस्सेवते इति रूपद्वयं, पुनः हरिः शेते हरिश्चेते इति रूपद्वयं दृष्टम्। पुनः तत्र इदानीम् अद्य अन्यानि सूत्राणि वयं पश्यामः। अद्य यदि समयः भवति चेत् वयं अत्र उत्वं यत्वं च समापयितुं प्रयत्नं कुर्मः। अतः अद्य अतो रोरप्लुदादप्लुते हसि च भो भको अघो अपूर्वस्य योषि पुनः हलि सर्वेषाम्। एतानि सूत्राणि द्रष्टुं प्रयत्नं कुर्मः। यावत् शक्यं तावत् पश्यामः अद्य। अस्तु, तत्र प्रथमं सूत्रम् अतो रोरप्लुदादप्लुते। अत्र एतत् सूत्रं कुत्र भवति? रु इत्यस्मात् उकारादेशः, अत्र रु इत्यस्य उकारादेशः अनेन सूत्रेण भवति। तथा अन्यसूत्रमपि अस्ति हसि च। अत्र एताभ्यां सूत्राभ्याम् उत्वं भवति इति ज्ञातव्यम्। अतः तत्र प्रथमं सूत्रम् अतो रोरप्लुदादप्लुते। तत्र पदचतुष्टयम्। अतः रोः अप्लुतात् अप्लुते, तत्र पुनः अनुवृत्तिः येङ्गः पदान्तात् अति इत्यस्मात् अति, ऋत उत् इत्यस्मात् उत्, पुनः संहितायाम् इत्याधिकारः प्रवर्तते अत्र। अत्र अर्थं पश्यामः चेत् अप्लुतात्, अत्र नाप्लुतः इति अप्लुतः, तस्मात् इति अप्लुतात्, पुनः अतः अवर्णात् इति अर्थः, अकारात् इति अर्थः। पुनः अप्लुते, पुनः नाप्लुतः अप्लुतः, तस्मिन् इति अप्लुते, पुनः अति अवर्णे परे रोः रु इत्यस्य इति अर्थः, उत् उकारः। अतः किम् उच्यते? अप्लुतात् अतः अप्लुते अति रोः उत् भवति। इत्युक्ते अवर्णात् परं विद्यमानस्य रोः अवर्णात् पूर्वं विद्यमानस्य रोः च उत्वं भवति। इत्युक्ते रोः ततः पूर्वम् अकारः, क्षम्यतां, रु ततः पूर्वम् अकारः, ततः परम् अकारः यत्र दृश्यते तादृशस्य रु इत्यस्य उकारः भवति इति उच्यते। The ru, which is ru, it is between two akaras, one akara in the before and the other akara in the later, and पूर्वतन अकारः अथवा अकारः अप्लुतः अकारः, तथा पराकारः अपि अप्लुतः अकारः।
अप्लुतः ह्रस्वः अकारः इति अर्थः। अतः अत्र किम् उच्यते, ह्रस्वः अकारः प्लस् रु प्लस् ह्रस्वः अकारः यत्र दृश्यते तत्र रु इत्यस्य उकारादेशः भवति। उत् इत्यनेन तत्र तकारस्य इत्संज्ञया लोपः, अतः केवलम् उकारः एव अवशिष्यते, अतः उकारः आदेशः भवति तत्र। पुनः अत्र अतः अति इत्यनेन तत्र तपरकरणं कृतमस्ति। अत्र तपरकरणेन तत्र ह्रस्वस्य अकारस्य एव ग्रहणं भवति, दीर्घस्य न भवति। अतः ह्रस्वकारः प्लस् रु प्लस् ह्रस्वकारः यत्र भवति तत्र रु इत्यस्य उकारादेशः इति सूत्रस्य अर्थः। तत्र सरलमेव सूत्रम्, अर्थम् उदाहरणमेकं पश्यामः। अत्र रामस् अस्ति, अत्र रामस् अस्ति आरम्भस्थितिः, तत्र ससदृशोरुः इत्यनेन सकारस्य ऋत्वं भवति, रामरु अस्ति। इदानीम् अत्र रु इत्येतत्तु द्वयोः अकारयोः मध्ये अस्ति। अत्र राम इत्यत्रापि अकारः अस्ति, अस्ति इत्यस्य आरम्भे अपि अकारः अस्ति। अतः उभयोः अकारयोः मध्ये रु अस्ति, अतः तादृशस्य रोः उत्वं भवति अनेन सूत्रेण। अतः राम उ अस्ति। पुनः तत्र राम उ अस्ति, अत्र राम अकारः, अत्र आदेशः उकारः, अनयोः संहितायाम् ओकारादेशः, गुणसन्धिः ओकारादेशः भवति। अतः रामोऽस्ति इति रूपम्, अन्तिमं रूपम्। क्वचित् तत्र अकारस्य लोपः भवति, अकारः लोपः न, अकारस्य पुनः रामो अस्ति, पुनः तत्र सन्धिः पुनः भवति, तेन अकारस्य लोपः अपि भवति इति दृष्टम् अस्माभिः अच्सन्धिप्रकरणे। तदानीं तत्र अकारस्य अश्रवणत्वात् तत्र अकारः अस्ति इति सूचयितुं तत्र अवग्रह चिह्नम् अत्र स्थाप्यते क्वचित्। अतः अवग्रह चिह्नं तु सर्वदा भवति इति न, विकल्पेन यदि इच्छामः वयं तत्र स्थापयितुं शक्नुमः। अतः रामोऽस्ति इत्येव रूपं लेखनावसरे तत्र उभयथा लिख्यते इति ज्ञातव्यम्। अतः रामस् अस्ति, पुनः ससुषुरुः रामरु अस्ति, अत्र अतोरूरप्लुदादप्लुते इत्यनेन रामवु अस्ति, पुनः सन्धिः क्रियते, अतः रामोऽस्ति इति रूपम्। It's a very, very simplest sutram. Rasvakara plus Visarga plus Rasvakara. The Visarga, it's not Visarga, it's a Ru. Then the Ru becomes U. So it's that simple. It's similar to our regular Visarga Sandhi Sutra. A plus Visarga plus A. The Visarga becomes U. The same way here. Instead of Visarga, it is Ru. So any questions here? अतः रोः अप्लुतात् अप्लुते अत्र अतः इति पञ्चमी विभक्ति तस्यामस्ति खलु। आम् आम्। अतः अप्लुतात् इति न प्लुतात्, तस्मात् अतः सप्तमी इति लिखितं तत्र, सप्तमी एकवचनम् इति स्लैड् मध्ये। ओ ओके, एतत्तु पञ्चमी खलु। पञ्चमी आम् आम्, क्षम्यताम्, पञ्चमी खलु। आम् आम्, पञ्चमी एकवचनं, तथा रोः षष्ठी एकवचनम्, अप्लुतात् इति पञ्चमी एकवचनम्, अप्लुते इति सप्तमी एकवचनं. The only first one is wrong. Okay, there why two forms. So while pronouncing, it's only one form, Ramosti, but while writing, optionally the avagraha symbol is generally kept to indicate there is a akara in the middle, but there is akara is not actually pronounced or should not be pronounced. Just to, in the writing we have two ways to write, but it's only one form. Yeah, I think there's a chat question about that. Okay. All right. So we'll move to the next one. So agrimam sutram asti hashicha. Hashicha iti द्विपदात्मकं सूत्रमिदं. हषि सप्तमी एकवचनान्तं रूपं च इति अव्ययम्.
अत्र ऋत उत् इत्यस्मात् पुनः उत् इत्यस्य अनुवृत्तिः, पुनः अतो रोरप्लुताद् प्लुते इत्यस्मात् अतो रोः अप्लुतात्, एतानि त्रीणि पदानि अनुवर्तन्ते। अत्र पदार्थं पश्यामः चेत् हश् वर्णे परे, अश्वर्णौ नाम मृदुव्यञ्जनम्, मृदुव्यञ्जने परे च उकारः भवति। इत्युक्ते अकारः रु अकारः तत्र उकारः उत् भवति, तथा अश्वर्णे परे अपि उत् भवति इति उच्यते। तन्नाम अकारः रु प्लस् अश्वर्णः। सो पूर्वतनसूत्रे रु प्लस् ह्रस्वः अकारः, अत्र रु प्लस् अश्वर्णः मृदुव्यञ्जनं यत्र भवति तत्रापि रु इत्यस्य उकारादेशः नाम उदादेशः भवति, इत्युक्ते उकारादेशः भवति इति उच्यते। दिस् इस् आल्सो वेरी सिम्प्लेस्ट सूत्रम्। इन् द प्रीवियस् सूत्रम् आ प्लस् रु प्लस् आ, and in the current sutram a plus ru plus ash. It's that simplest sutram it is. So udaharanam pashyamah chet ramas gacchati. So ramas gacchati, sasushoruhu ramaru gacchati. इदानीम् अत्र रु इत्येतत्तु अकारात् परम् अस्ति, हश्वर्णात् पूर्वम् अस्ति। अत्र गकारः मृदुव्यञ्जनमस्ति, अतः हश्वर्णः, हश्वर्णात् पूर्वमस्ति, अतः रु इत्यस्य उकारादेशः भवति, रामौ गच्छति। पुनः सन्धौ कृते रामो गच्छति इति रूपम्। Alright, the next one, शिवस्वन्द्यः। शिवस्वन्द्यः, अत्रापि ससोषोरुः शिवरु वन्द्यः, and शिवहु, अत्र रु इत्येतत्तु अकारात् परम् अश्वर्णात् पूर्वम्, अत्र वकारः अपि मृदुव्यञ्जनम्, अतः अश्वर्णः, अतः रु इत्यस्य उकारादेशः। पुनः शिवहु वन्द्यः, सन्धौ कृते शिवो वन्द्यः इति रूपम्। अत्र एतेन अयं मार्गः स्पष्टः इति मन्ये। अत्र उत्वं तु कुत्र भवति? ह्रस्व अकारात् परं यत्र रु इति विद्यते तत्रैव उत्वं भवितुम् अर्हति। तत्रापि रु इत्यस्मात् परं ह्रस्वः अकारः वा अथवा हश्वर्णः वा भवति चेत् तादृशस्य एव रु इत्यस्य उत्वं भवति इति ज्ञातव्यम्। Is it clear? So this path it can take only Raswakara plus Ru plus either Mriduvenjanam or Raswakara. Only in those two cases it can take the U path. Astu, dhanyavadah. Vayam punah melishyaमः.